श्रीनामविद्यवतो श्रीसरस्वत्यै नमः। वेदसे सुनवामसोमवराजे यतो विदहाति वेदः समःपर्षदपि दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः स्वामग्निवर्णां तपसायत्रुं वैरोचनीं कर्मफलेषु युक्तां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयातव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च वृत्वे बहुलान पूर्वे भवालोकायतनयाय शय्योः विश्वामिनो दुर्गः जातवेदः सिन्धुन्नदावादुरिकादिपरिषे अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यमिता तनूनाम् रतनाजितपुं सह बालमुग्रमग्निकुम्भुवेन परमास्तदस्तात् तनःस्पर्शदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकवीर्यो अध्वरेषु सराज्यहोतानव्यस्य सत्सि